प्रणमामि महोदयाः। नमः। परन्तु प्रणमामि महोदयः। सर्वेभ्यः प्रणमामि महोदयः। भवतु आरम्भं करोतु भो। आं महोदयः। सन्ति आम् दर्शनशास्त्रस्य अस्मिन् साङ्ख्यकारिकायाः तत्त्वविवेचनवर्गे भवतां सर्वेषां संस्कृतानुरागिणां गुरूणां च स्वागतं। नमः। इदानीं यथा वयं जानीमः, अद्य आरभ्य दर्शनशास्त्रस्य वर्गः इदानीं चलिष्यति। तस्मिन् वर्गे साङ्ख्यकारिका इति ग्रन्थस्य तत्त्वविवेचनं भविष्यति। अतः तस्य वर्गस्य प्रारम्भे अहम् अद्यतनं मङ्गलाचरणं कर्तुं श्रीमन्तं राम अचल महोदयं सादरं प्रार्थयामि। एभिः महोदयः वयं परिचिताः एव अस्मः पूर्वतः एव, किन्तु तथापि एते महोदयाः सम्प्रति अत्रैव झारखण्डे देवगृहजनपदस्य मधुपुरे एकस्मिन् उच्च +2 विद्यालये +2 शिक्षकरूपेण संस्कृतशिक्षकरूपेण कार्यं कुर्वन्तः सन्ति। पुनः संस्कृतभारत्यामपि तस्य जनपदस्य सहसंयोजकरूपेण कार्यम् अपि कुर्वन्ति एते महोदयाः। इदानीम् अहं मङ्गलाचरणार्थं महोदयं सादरं निवेदयामि। महोदयः। जी, सर्वेभ्यो नमो नमः। अज्ञानतिमिरान्धस्य ज्ञानानञ्जनशलाकया चक्षुन्मीलनं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादः। प्रणमामि। आं धन्यवादाः महोदयाः। भवद्भिः यद् मङ्गलाचरणं कृतं, यत् सत्यमस्ति यत् संस्कृतभारत्याः तत्त्वावधाने एव एषः कार्यक्रमः प्रचलति, किन्तु अत्र उक्तम् आत्मानमाहुतं मन्ये इति, किन्तु तथापि एते महोदयाः आचार्याः ये सन्ति प्रतिदिनं श्रमं कुर्वन्ति, किन्तु अस्माकम् आत्मानमाहुतं मन्ये इति किं? वयं समयम् अपि न दद्मः। 1 होरापर्यन्तम् अस्माकं कृते एव एषः वर्गः प्रचलति, किन्तु तथापि संख्या तादृशी न भवति। अतः अहं निवेदनं करोमि पुनः सर्वेषां पक्षतः यत् अस्माकं संख्या भवेत्, यतोहि एषः वर्गः अस्माकं कृते एव अस्ति। महोदयाः आचार्याः स्वकीयं समयं निष्कास्य अत्र श्रमं कुर्वन्ति। अतः वयं प्रतिदिनम् अवश्यमेव अत्र भवामः, समयं दास्यामः च। इदानीम् अद्यतन व्याख्यानस्य यथा वयं जानीमः साङ्ख्यकारिकायाः तत्त्वविवेचनं भविष्यति इदानीम्। अतः तस्य वर्गस्य प्रारम्भे अहम् अद्यतन व्याख्यानस्य आचार्यान् महोदयान् सादरं प्रार्थयामि। महोदयाः। धन्यवादः। अद्य प्रभृति साङ्ख्यकारिका या विवेचनं भविष्यति। पूर्वमपि दर्शनशास्त्रदृष्ट्या अस्माभिः ग्रन्थद्वयस्य विवेचनं जातम् अस्ति।
तत्र वेदान्तसारः आसीत्। पुनश्च द्वितीयः कः आसीत् भो? योग शास्त्रम् आसीत्। योगसूत्रम् योगसूत्रम् आसीत्। पातञ्जलि योगसूत्रम्। आम्, तथा अक्षय तृतीयातः विस्मरणं प्रारम्भः जातः आसीत् योगसूत्रम्। योगसूत्रेणैव तु आरम्भः जातः आसीत्, तदनन्तरं वेदान्तसारः आसीत्। अस्तु, पुनः वयं दर्शनशास्त्रे एव आगताः स्मः। तर्हि अद्य प्रभृति साङ्ख्यकारिका अस्ति। साङ्ख्यदर्शनम् आस्तिकदर्शनेषु अस्ति। किं नाम आस्तिकदर्शनं, किं नाम नास्तिकदर्शनम्, एतस्मिन् विषये विवेचनं जातमस्ति। केवलं संक्षेपेण किञ्चित् उक्त्वा तदनन्तरं साङ्ख्यकारिकां स्वीकुर्मः। मया उक्तमासीत् यत् नास्तिकः यः भवति सः वेदनिन्दकः भवति। अर्थात् वेदस्य प्रामाण्यं यः स्वीकरोति सः आस्तिकः। परन्तु सामान्यतया समाजे एषा प्रसिद्धिः अस्ति, यः ईश्वरं स्वीकरोति सः आस्तिकः अस्ति, यः ईश्वरं न स्वीकरोति सः नास्तिकः अस्ति। सर्वे निश्चयेन 95% जनाः तु अस्माकं देशे अपि इत्थमेव कथयिष्यन्ति। अस्तु, परन्तु यः वेदानां प्रामाण्यं स्वीकरोति सः भवति आस्तिकः। एकः अन्यः अपि विषयः आगच्छति यत् यः परलोकं स्वीकरोति सः आस्तिकः भवति, यः परलोकं न स्वीकरोति सः नास्तिकः भवति। इत्थं त्रिधा विवेचनं जायते। परन्तु दर्शनस्य यदा विवेचनं जायते तदा दर्शनस्य प्रतिपादने केवलम् एकः एव सिद्धान्तः अस्ति, यः वेदानां प्रामाण्यं स्वीकरोति सः अस्ति आस्तिकः इति। इत्थं षड् दर्शनानि सन्ति, यानि आस्तिक दर्शनानि सन्ति। यतोहि एतानि षड् दर्शनान्यपि स्थाने स्थाने वेदानां प्रामाण्यं स्वीकुर्वन्ति। वेदेषु अर्थात् वैदिक साहित्ये ये विषयाः विवेचिताः सन्ति तान् एते स्वीकुर्वन्ति। केवलं सामान्यरूपेण उल्लेखं करोमि। तत्र मीमांसा वेदान्त, मीमांसा दर्शनं पूर्वमीमांसा उच्यते, वेदांत दर्शनम् उत्तरमीमांसा। मीमांसा दर्शनस्य यः प्रवर्तकः अस्ति सः जैमिनी मुनिः अस्ति। पुनः वेदांत दर्शनस्य यः प्रवर्तकः अस्ति सः बादरायण व्यासः अस्ति। तर्हि तस्य एतेषां सर्वेषां शरणामपि प्रारम्भिकाः ग्रन्थाः ये सन्ति ते सूत्ररूपेण सन्ति। अर्थात् मीमांसा सूत्रम, वेदांत सूत्रम। परन्तु अग्रे गत्वा वेदांत सूत्रम एव ब्रह्मसूत्रम इति उक्तम् अभवत्। वस्तुतः यदा शंकराचार्यः आगतः सः उक्तवान् यत् ब्रह्म विवेचनम् एव तु महत्वपूर्णम् अस्ति, अत एव अहं मन्ये ततः प्रभृति वेदांत सूत्रस्य नाम ब्रह्मसूत्रम् आगतम्। परन्तु वेदांत सूत्रम् एव वास्तविकं नाम अस्ति। वस्तुतः सर्वेषां दर्शनानाम् इत्थमेव अस्ति। पुनश्च न्यायदर्शनं वैशेषिकदर्शनं च। न्यायदर्शनस्य यः प्रवर्तकः अस्ति सः अक्षपाद गौतमः। पुनश्च वैशेषिकदर्शनस्य अस्ति महर्षि कणादः। तदनन्तरं सांख्यदर्शनं, योगदर्शनं। योगदर्शन विषये तु अस्माभिः विवेचनं जातमेव अस्ति। सांख्यदर्शनस्य यः सूत्रग्रन्थः अस्ति तस्य प्रणेता अस्ति महर्षि कपिलः।
पुनश्च योगसूत्रस्य रचयिता अस्ति महर्षि पतञ्जलि। तर्हि साङ्ख्यसूत्रम् इति यत् पुस्तकमस्ति तत् प्राप्यते, पूर्णतया प्राप्यते, परन्तु एतस्मिन् विषये विद्वांसः विवदमानाः सन्ति। ते कथयन्ति यत् कपिलमुनेः यत् साङ्ख्यसूत्रम् अस्ति तत्र सम्भवतः अधुना यत् साङ्ख्यसूत्रं मिलति तत्र किञ्चित् वक्तुं शक्यते यत् तत्र किञ्चित् समन्वयनं केनापि तत्र किञ्चित् परिवर्तनादिकं कृतमस्ति। अत एव साङ्ख्यदर्शनस्य सर्वेषां दर्शनानां सूत्रग्रन्थाः ये सन्ति ते एव आधारभूताः सन्ति, परन्तु एकं साङ्ख्यदर्शनमेव दर्शनमस्ति यस्य आधारभूतग्रन्थरूपेण साङ्ख्यकारिका स्वीक्रियते। यद्यपि साङ्ख्यसूत्रं प्राप्यते, परन्तु साङ्ख्यसूत्रस्य तथा प्रामाणिकता नास्ति यथा साङ्ख्यकारिकायाः अस्ति। अत एव प्रायः सर्वत्रापि साङ्ख्यसूत्रस्य अध्यापनं न भवति, अपि तु साङ्ख्यकारिकायाः भवति। साङ्ख्यकारिका मन्यते यत् ख्रीस्तपूर्वतः 2य शताब्द्याम् अस्य ग्रन्थस्य रचना, अर्थात् अयमपि ग्रन्थः बहु प्राचीनः। साङ्ख्यकारिकायाः यः रचयिता अस्ति तस्य नाम अस्ति ईश्वरकृष्णः इति। तर्हि ईश्वरकृष्णेन साङ्ख्यकारिका रचिता। तत्र प्रायः 70 कारिकाः सन्ति। कारिका का भवति इति मया उक्तमासीत् यत् शास्त्रेषु ये श्लोकाः भवन्ति ते श्लोकाः कारिका इति कथ्यन्ते। तर्हि कारिकारूपेण प्रायः 70 कारिकाः अत्र सन्ति। वस्तुतः 70 एव केवलं न सन्ति, अपि तु 270, 370 इत्यादि रूपेण प्राप्यते। केचन तु कथयन्ति यत् केवलं 68 एव कारिकाः मूलकारिकाः सन्ति साङ्ख्यदर्शनस्य। भवतु एते विषयाः सन्ति। अस्य अपरं नाम हिरण्यसप्ततिः, कनकसप्ततिः, सुवर्णसप्ततिः इत्यादि रूपेण सुवर्णमय रूपेण एताः कारिकाः सन्ति। इत्थं चीन देशे सुवर्णसप्ततिः इति नाम प्रसिद्धमस्ति। तत्र ततः अपि बहवः ग्रन्थाः प्राप्ताः सन्ति, न केवलं साङ्ख्यस्य अपि तु अन्येषां दर्शनानाम् अन्येषां शास्त्राणामपि ग्रन्थाः तत्र उपलभ्यन्ते। भवतु, तर्हि इत्थं साङ्ख्यकारिका या अस्ति तत्र प्रायः इति वयं वदामः 70 कारिकाः सन्ति। यद्यपि अस्माकं पार्श्वे यः साङ्ख्यकारिकायाः ग्रन्थः अस्ति तत्र सर्वत्रापि 270 कारिकाः सन्ति। अस्तु, तर्हि साङ्ख्यदर्शनं यदस्ति तस्य किं कथं नामकरणं जातम्? जनाः सामान्यतया कथयन्ति यत् अत्र संख्यायाः परिगणना अस्ति, 25 तत्त्वानि। इत्थमेव प्रायः ये विषयाः प्रतिपादिताः सन्ति तत्र सर्वत्रापि भेदानां परिगणने संख्यायाः उल्लेखः अस्ति। अत एव संख्यादृष्ट्या साङ्ख्यदर्शनं। परन्तु एषः विषयः नास्ति। वस्तुतः चक्षिङ्ख्याय इति धातोः ख्याय इति धातोः समुपसर्गे कृते संख्या शब्दः निष्पद्यते। असंख्या इति शब्दे तत्र अण् प्रत्यये कृते साङ्ख्य शब्दः आगतः अस्ति। अतएव यत्र एतादृशानां विषयाणां विवेचनं भवति, यत्र किमपि विवेकदृष्ट्या विवेकख्यातिदृष्ट्या
वर्णनं प्राप्यते तत् दर्शनं सांख्यदर्शनं जातमिति जनाः कथयन्ति। वस्तुतः एषः अपि विषयः अस्माकं विवेच्यः नास्ति। तर्हि अनेन प्रकारेण सांख्यदर्शनं यदस्ति तद्विषये इदमपि उच्यते यत् सांख्यदर्शनं सैद्धान्तिकं दर्शनमस्ति तस्यैव व्यावहारिकं रूपं योगदर्शने प्राप्यते। अतः एव सांख्ययोगयोः एकत्वं स्वीक्रियते। योगदर्शने अपि किं कथ्यते, ये विषयाः अत्र विवेचिताः सन्ति प्रायः त एव विषयाः तत्रापि विवेचिताः सन्ति। अत्र पञ्चविंशति तत्त्वानां विवेचनम् अस्ति, तत्रापि तत्त्वानां विवेचनम् अस्ति। इत्थं ये विषयाः अत्र विवेचिताः सन्ति तेषामेव व्यावहारिकं रूपं प्रायोगिकं रूपम् इति योगदर्शने अस्ति इति कथ्यते। यद्यपि तत्र षड्विंशति तत्त्वानां विवेचनं जायते परन्तु मूलतः तत्रापि पञ्चविंशति तत्त्वानि एव सन्ति। तत्र तु षड्विंशति तत्त्वरूपेण उक्तमस्ति ईश्वरप्रणिधानाद्वा अर्थात् अभ्यास वैराग्याभ्यां यदि निरोधः न भवति योगस्य प्राप्तिः न भवति तदा ईश्वरप्रणिधानेनापि योगस्य प्राप्तिः भवितुमर्हति। अतएव षड्विंशति तत्त्वरूपेण ईश्वरस्य विवेचनम् अस्ति इति। परन्तु मया उक्तमेव आसीत् यत् यदि कोऽपि अभ्यास वैराग्याभ्यां चित्तवृत्तेः निरोधं करिष्यति तदा सः मुक्तः भविष्यति, सः योगस्य प्राप्तिं करिष्यति। तदर्थम् ईश्वरस्य का आवश्यकता? अस्तु, सः विषयः भिन्नः अस्ति। अतः एव पञ्चविंशति तत्त्वानि यानि सन्ति तानि एव मुख्यतया सन्ति, तेषामेव विवेचनं योगदर्शने अपि प्राप्यते। अस्तु, अधुना सांख्यकारिका। सांख्यकारिका यथा मया उक्तं यत् अत्र कारिकाः सन्ति तर्हि कारिकारूपेण विवेचनं जायमानमस्ति। मत्पार्श्वे सांख्यदर्शनस्य पुस्तकानि बहूनि आसन् परन्तु न ज्ञायते के नीतवन्तः। तत्र गौडपादस्य भाष्यम् आसीत् मत्पार्श्वे बहु सम्यक् रूपेण, केवलं संस्कृते नैव आसीत्। तत् पुस्तकं मह्यम् अति रोचते स्म परन्तु तत् न प्राप्यते। एकम् अन्यत् अपि आसीत्, नास्ति अधुना। भवतु, अन्य सांख्यकारिका ग्रन्थाः सन्ति मत्पार्श्वे। तत्र सांख्यकारिकायां प्रथमा कारिका दुःखत्रयाभिघाता जिज्ञासा तदपकेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो भावात्। इत्थम् अत्र दुःखशब्देनैव सांख्यकारिकायाः आरम्भः अस्ति। न केवलं सांख्यदर्शनम् अपितु अस्माकं भारतीय दर्शनानि कथ्यन्ते यत् दुःखवादी दर्शनानि सन्ति। तत्र आस्तिकदर्शनानि अपि भवेयुः, नास्तिकदर्शनानि अपि भवेयुः। सर्वाणि दर्शनानि दुःखवादी दर्शनानि सन्ति। नास्तिकदर्शनेष्वपि विचारवाकः इत्थं कथयति यावत् जीवेत् सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत्, है न? परन्तु तत्रापि सः दुःखस्य तु उल्लेखं करोत्येव। परन्तु बौद्ध दर्शनं, जैन दर्शनं सर्वत्रापि दुःखस्य चर्चा अस्ति। दुःखस्य समापनं कथं भवेत् अस्यैव प्रतिपादनम् अस्ति मुख्यतया बौद्ध दर्शने जैन दर्शने च। अस्माकं भारतीय दर्शनेष्वपि आस्तिक दर्शनेष्वपि
एषा एव स्थितिः अस्ति। सांख्यदर्शनं तु साक्षात् स्पष्टतया प्रारम्भम् एव करोति दुःखशब्देन। तत्र सांख्यकारिकायाम् उक्तमस्ति दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ। दुःखत्रयाभिघातात् दुःखत्रयेन अभिघातः भवति अस्माकम् उपरि। वयं दुःखत्रयेन सर्वदैव पीडिताः भवामः। तर्हि किं वयं सर्वदैव पीडिताः एव भवामः? तेन कथं निष्कृतिः स्यात्? अत एव उक्तमस्ति दुःखत्रयाभिघातात् जिज्ञासा तदपघातके हेतौ। तदपघातके हेतौ जिज्ञासा कार्या। तस्य कथम अपघातः भवेत्, तस्य कथम नाशनं भवेत्, समापनं भवेत्, तेन कथम निष्कृतिः भवेत् अस्माकम्, एतदर्थम् अस्माभिः जिज्ञासा करणीया। तत् हेतोः इति कारणात् जिज्ञासा करणीया। अर्थात किं वयं समाजे जीवने स्मः, संसारे स्मः, तर्हि सर्वदैव दुःखत्रयेण पीडिताः भूत्वा एव अन्ते मरणं प्राप्नुमः? किम् इदमेव अस्माकं स्थितिः भविष्यति। अत एव सांख्यदर्शनं चिन्तयति यत् न अत्र तस्य कथम अपघातः भवेत्, तस्य कथम नाशः भवेत्, एतदर्थम् अस्माभिः जिज्ञासा करणीया। ज्ञातुमिच्छा जिज्ञासा। मया उक्तमासीत् कोऽपि कथयिष्यति अत्र कः प्रत्ययः अस्ति? जिज्ञासा। ये छात्राः सन्ति ते एव कथयन्तु। शिक्षकाः सनन्त अस्ति, सनन्त। तर्हि जिज्ञासा इत्यस्य विग्रहं करोतु। ज्ञातुमिच्छा जिज्ञासा। ज्ञातुमिच्छा जिज्ञासा। कः अस्ति? पारङ्गतः अस्ति भो? आं महोदय। भवान् तु पारङ्गतः एव उक्तवान्। नाम्ना एव भवान् पारङ्गतः। हरि महोदय, जिज्ञासा विषय विचारे लक्षणा। जिज्ञासा विषय विचारे लक्षणा। विचारे लक्षणा। आम अर्थ संग्रह। अरे संग्रहे तु भविष्यति कदापि। सांख्यकारिकानन्तरम् अहं चिन्तयामि अर्थसङ्ग्रहस्यापि कश्चित् अंशः भवेत्। मम मनसि सः अपि विषयः अस्ति, परन्तु सम्पूर्णः तु न भविष्यति। तथापि भवेत्। तर्हि जिज्ञासा, ज्ञातुम् इच्छा जिज्ञासा, पठितुम् इच्छा विपठिसा, पातुम् इच्छा पिपासा, इत्थं शब्दाः एते भवन्ति। तर्हि जिज्ञासा, तर्हि एतदर्थम् अस्माभिः जिज्ञासा करणीया इति। अधुना कथं त्रयाणां दुःखानां नाशः भविष्यति एतस्मिन् विषये उक्तमस्ति दृष्टे सा पार्था चेत्। दृष्टेनैव उपायेन वयं त्रिविध दुःखानां नाशं कर्तुं समर्थाः स्मः। तर्हि उच्यते सांख्यदर्शनानुसारं न दृष्टेन उपायेन अस्य नाशः भवितुं नार्हति। तर्हि कथं न भविष्यति? अत्रैव उच्यते चेत् नैकान्तात्यन्ततो भावात्।
एकांततः अनिवार्यतः एकांततः अर्थात अत्यंततः अर्थात पूर्णतः। तर्हि अनिवार्यतायाः अभावः अस्ति, पूर्णतायाश्च अभावः अस्ति। अतएव दृष्टेन उपायेन दुःखत्रयस्य नाशः भवितुं नार्हति। एतस्मिन् विषये पुनः किञ्चित् विस्तरेण विचारः भवेत्। किं नाम दुःखत्रयम्? त्रिविधानि दुःखानि कानि? तत्र आध्यात्मिकम्, आदिदैविकम्, आदिभौतिकं च। सर्वत्रापि आदिशब्दस्य आध्यात्मिकम्, आत्मनि भवम्, अध्यात्मम्। तर्हि आध्यात्मिकं दुःखं यत् भवति तत् वस्तुतः कथयतु यत् अस्माकं शरीरे यत् दुःखं भवति, वस्तुतः अस्माकं शरीरे एव सर्वाणि दुःखानि भवन्ति, परन्तु साक्षात् यानि दुःखानि अस्माकं शरीरे भवन्ति तानि आध्यात्मिक दुःखानि सन्ति। आध्यात्मिकं दुःखमपि द्विविधं भवति, शारीरं मानसं च। शरीरे यत् दुःखं भवति तद् दुःखं शारीरिकं दुःखम्। अब मनसि यस्मिन् विषये आयुर्वेद शास्त्रे भूत विद्यायाः उल्लेखः अस्ति, तत्र अष्टाङ्गायुर्वेदस्य विवेचनं भवति। तत्र भूत विद्या या अस्ति तेन मानसिक रोगाणां तत्र विवेचनं जायते। तर्हि शरीरेषु यत् दुःखं जायते तत् दुःखं भवति शारीरिकं दुःखं। यथा व्रणः अभवत्, ज्वरः अभवत्, अधुना कोरोना जातः, तर्हि एतानि दुःखानि यानि सन्ति तानि शारीरिक दुःखानि सन्ति। अपरन्तु मानसिक दुःखानि, अहं यत्र भवामि ततः प्रायः 7 किलोमीटर दूरे मनोचिकित्सालयः अस्ति काके नगरे। रांची इति अस्माकं प्रसिद्धं स्थानमस्ति। तत्र कथ्यते यत् सम्पूर्णे देशे मानसिक चिकित्सालय रूपेण सर्वोत्कृष्टा व्यवस्था अत्रैव अस्ति। तर्हि मनोरोगिणः ये भवन्ति सः रोगः अपि अस्माकं शरीरे एव भवति। इत्थम् आध्यात्मिकं दुःखं यदस्ति तस्य द्वैविध्यं भवति, शारीरिकं मानसिकं च। आदिदैविकं देवानामिदं दैवम्। तर्हि देव इति शब्दस्य उल्लेखः अस्ति अत्र ऋग्वेदस्य प्रथमेव मन्त्रे ओम अग्निमीडे पुरोहितं यज्ञस्य देवं ऋतुजं होतारं रत्नधातमम् इति। तत्र देवशब्दः अस्ति। यः द्युतिशीलः भवति, दीप्तिमान् भवति इति शायनः कथयति। तत्र शायनाचार्येण उक्तमस्ति, अर्थात् येषां मध्ये द्योतनं दीप्तिमत्ता भवति ते देवाः भवन्ति। अतएव ब्रह्माण्डे यत् सर्वं सूर्यचन्द्रादयः सन्ति, अथवा यदि वयं देवानां स्थितिं स्वीकुर्मः ते देवाः अपि ये भविष्यन्ति, यक्ष राक्षसाः इत्यादयः ये भविष्यन्ति ते सर्वे देवाः इति नाम्ना बोध्यन्ते। तैः यत् दुःखं जायते
आदिदैविकम् ग्रीष्मकालः आगतः वर्षाकालः आगतः शीतकालः आगतः तर्हि अत्रापि यत् कष्टं भवति यत् दुःखं जायते तत् सर्वं दुःखं यदस्ति तत् आदिदैविकं दुःखम् इति। पुनः तृतीयं दुःखं भवति आदिभौतिकम्। भूत इति शब्दः यः अस्ति, यदि भूत शब्द भूत प्रेत पिशाचादिकस्यापि उल्लेखं तेन जायते, अतएव भूत विद्या भूत भाषा पिशाच भाषा इति पैशाची प्राकृत विषये उक्तमस्ति, परन्तु अत्र भूत इति शब्दः जीव इत्यस्य बोधकः अस्ति। वस्तुतः भूत इति शब्दः जीवस्य पर्यायवाची रूपेण अस्ति, अर्थात् जीवैः यत् दुःखं जायते तत् आदिभौतिकम्। वयं मार्गे गच्छामः, तस्मिन् समये कोऽपि हिंस्रः पशुः घातयति, तर्हि तत्र आदिभौतिकं दुःखम्। जीवेषु सर्वाधिकः हिंस्रः जीवः कः अस्ति? कोऽपि कथयिष्यति? मनुष्यः एव। मनुष्यः एव, सत्यं। सर्वाधिकः हिंस्रः मनुष्यः भवति। एषः एव अहम् उक्तवान् आसम् कदापि यत् एषः एव यदि वेदांत दर्शनस्य प्रतिपादने मया उक्तमासीत् यत् दिनकरस्य या कथा अस्ति तेन ज्ञायते यत् अस्माकं हृदये एव देवत्वस्य वासः अस्ति, दानवत्वस्यापि वासः अत्रैव अस्ति। अतः एव मनुष्यः यदा दानवः जायते सः सर्वाधिकः दुष्टः भवति। तर्हि मनुष्यैः अपि कस्यापि मनुष्यस्य यत् दुःखं जायते तत् दुःखम् अपि आदिभौतिकं दुःखम्। इत्थं दुःखानां त्रैविध्यम् अस्ति। आध्यात्मिकं तत्र द्वैविध्यं शारीरं मानसं च, आदिदैविकं पुनश्च आदिभौतिकं। दैहिक दैविक भौतिक तापा इत्थं तुलसीदासेन रामचरितमानसे उक्तम् अस्ति। तर्हि दैहिक दैविक भौतिक आध्यात्मिक आदिदैविक आदिभौतिक इत्थं दुःखत्रयम् अस्माकं जीवने अस्ति। इदं तु निश्चितमस्ति। तर्हि अनेनैव दुःखत्रयेण वयं संसारे पीडिताः स्मः। किम् अनेनैव प्रकारेण अस्माकं जीवनं चलिष्यति? तर्हि चिन्तकाः चिन्तयन्ति यत् न एतैः दुःखैः वयं मुक्ताः भवामः। अतएव दुःखत्रयाभिघातात् दुःखत्रयस्य अभिघातेन जिज्ञासा तदपघातके हेतौ, तस्य अपघातके हेतौ, तस्य नाशार्थं यत् कारणं भवितुमर्हति तदर्थं जिज्ञासा करणीया। ज्ञातुम् इच्छा अस्माकं भवेत् यत् केन प्रकारेण त्रिविध दुःखस्य नाशः भविष्यति। तर्हि पूर्वपक्षरूपेण आगच्छति यत् दृष्टेन उपायेन।
ये रोगाः भवन्ति तेषां रोगाणां नाशार्थं औषधादयः सन्ति। तैः वयं तैः रोगैः मुक्ताः भविष्यामः। तर्हि दृष्टेन उपायेनैव दुःखस्य नाशः भवितुमर्हति। परन्तु सांख्यकारिकाकारः ईश्वरकृष्णः कथयति यन्न दृष्टे सा अपार्था चेत् न। दृष्टे न उपायेन, दृष्टेन अर्थात प्रत्यक्षेण उपायेन, दृष्टेन अर्थात प्रत्यक्षेण। तर्हि प्रत्यक्षेण उपायेन त्रिविध दुःखस्य नाशः भवितुं नार्हति। त्रिविध दृष्टेन उपायेन तेषां दुःखानां नाशः भवितुं नार्हति। कथं नार्हति? वयं पश्यामः यत् यदा वयं रुग्णः ज्वरः अस्ति पैरासिटामोल् स्वीकुर्मः, ज्वरः नष्टः जायते। अत्र सांख्यकारिकायाम् उच्यते यत् न अत्र द्वैविध्यं प्राप्यते। किं किमस्ति तत्र पूर्वम् उच्यते चेत् न एकान्ततः अत्यन्ततश्च अभावः भवति। एकान्ततः अर्थात अनिवार्यता निश्चयेन वयं ज्वरपीडिताः भवामः। अधुना मया उक्तं यत् पैरासिटामोल् अस्माभिः स्वीक्रियते तेन ज्वरस्य नाशः भवति, परन्तु अनिवार्यं नास्ति। यदि टाइफाइड भवति तत्र अन्य कार्यं न चलति। अतएव अनिवार्यता नास्ति। द्वितीयः दोषः एषः अपि अस्ति यत् एकान्ततः न एकान्ततः अत्यन्ततश्च। अत्यन्ततः अर्थात अस्य ग्यारंटी ट्रस्ट यत् पुनः न भविष्यति। पूर्णतया तस्य नाशः भविष्यत्येव इदमपि वक्तुं न शक्यते। अतएव दोषद्वयम् अत्र आगच्छति। एकान्ततः अत्यन्ततश्च। अनिवार्यतः तस्य नाशः न भवति, पुनश्च पूर्णतया अस्य नाशः न भवति। अनिवार्यरूपेण दुःखस्य नाशः भविष्यति। ऋणस्य पूर्णतया नाशः भविष्यति अनेन औषधेन इति कोऽपि वक्तुं न शक्नोति। यदि एकवारं भविष्यत्यपि पुनः सः रोगः पुनः न भविष्यति इत्यस्यापि कल्पना कर्तुं शक्यते। अतएव एकान्ततः अत्यन्ततश्च अनिवार्यतः पुनश्च पूर्णतया अभिप्रायः एषः एव अस्ति। अर्थात् अनिवार्यरूपेण दृष्टेन उपायेन त्रिविध दुःखानां नाशः भविष्यति इति कल्पना कर्तुं न शक्यते। पुनश्च यदि एकवारं दुःखस्य नाशः जायते अपि तथा दोषः तत् दुःखं नागमिष्यति इदमपि वक्तुं न शक्यते। तदेव पूर्णतया तस्य दुःखस्य नाशः भविष्यति इदमपि वक्तुं न शक्यते। अतएव दोषद्वयस्य आगमनं दृष्टे उपाये भवति। एकान्ततः अत्यन्ततश्च।
महोदयानां इदानीं कट् जातमस्ति, पुनः आगमिष्यन्ति। कदाचित् नेट्वर्क् समस्या वर्तते, अत एव प्रतीक्षारताः वयम्। आमाम्। बपु महोदय, वार्ता जाता महोदय आगच्छन् अस्ति। हा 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 वयं प्रतीक्षारताः भवामः। जी नमस्कार। हाँ, प्रणाम प्रणाम, बोलिए। हाँ हाँ, चल रही है। बस 15 मिनट, 10-15 मिनट में। ठीक है, ठीक जी, ठीक। क्या? हम्म, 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 ठीक। हम, हाँ, तो 15 मिनट में हम करते हैं, फिर बात करें डिटेल में। ठीक। हाँ, श्रूयते? आं महोदय, श्रूयते। श्रूयते महोदय। अभवत्। तर्हि इत्थं प्रथमायां कारिकायां एषः विषयः आगतः अस्ति। अग्रे भवामि। द्वितीया कारिका अस्ति दृष्टवदानुश्रविकः स यविशुद्धिक्षयातिशययुक्तः तद्विपरीतः श्रेयान् व्यक्ता व्यक्तज्ञ विज्ञानात्। अत्र प्रतिपादनं किञ्चित् विस्तरेण भविष्यति, अतएव श्वः एतस्मिन् विषये
विवेचनं भविष्यति। मत्पार्श्वे एकम् इदं पुस्तकम् अस्ति, सः प्यारीमोहन पट्टनायकः अस्ति। तत्र श्री जगन्नाथ संस्कृत विश्वविद्यालये सः आसीत्, अधुना एषः अपि अवकाश प्राप्तः अस्ति। तेन रेखाचित्ररूपेण सर्वे विषयाः प्रतिपादिताः सन्ति। अहं मध्ये मध्ये इदं सर्वं प्रेषयिष्यामि। यथा दुःखत्रयविषये अत्र तेन विस्तरेण विवेचितमस्ति, केन प्रकारेण दुःखं त्रिविधं दुःखं भवति। तत्र आदिभौतिकं दुःखं, तत्र जरायुज अंडज स्वेदज उद्भिज इत्यादि रूपेण तत्पूर्वम् अहमपि एतस्मिन् विषये उक्तमेव आसम्। तर्हि इत्थं चत्वारः ये जीवाः भवन्ति, तैः जीवैः यद् दुःखं भवति तत् दुःखम् आदिभौतिकं भवति, आदिदैविकं भवति। अग्न्युत्पातात्, जलसंप्लवात्, प्रचण्डवातात्, वज्रपातात् इत्यादि रूपेण इत्थं तेन रेखाचित्रम् अत्र स्थापितमस्ति। अस्तु, अद्य एतावदेव भवेत्। यदि कोऽपि प्रश्नः स्यात्, आशंका स्यात्, भवेत्, जिज्ञासा स्यात्। प्रणमामि आचार्य रामचल। अत्र प्रायशः वयं पश्यामः कि ग्रन्थारम्भे मङ्गलाचरणं भवति। अत्र दुःखत्रयस्य उपस्थापनम् आचार्याः कुर्वन्ति, परन्तु तत्र वदति तस्य अवघातः इति वदन्ति, परन्तु अस्य किञ्चित् विशेषार्थः अस्ति अहं चिन्तयामि। वस्तुतः सांख्य दर्शनं यदस्ति तद् दर्शनम् ईश्वर तत्त्वं न स्वीकरोति। अहं तु हास्येन कथयामि यत् सांख्यकारिकायाः रचयिता अस्ति तस्य नाम अस्ति ईश्वर कृष्ण, परन्तु सः एतादृशः अस्ति यः स्वस्य नाम्नः अपि सार्थकतां न प्रतिपादयति। तस्य नाम ईश्वरः कृष्ण, ईश्वर कृष्ण, तथापि ईश्वरस्य प्रतिपादनं एषः न करोति। महोदय, अस्मिन् विषये एव मम किञ्चित् जिज्ञासा अस्ति। अतः ईश्वरं न स्वीकरोति, तर्हि यत्र वेद प्रमाण्यं स्वीकृत्य षड्दर्शनम् आस्तिक दर्शनं भवति। पूर्णतया वेदानां प्रामाण्यं स्वीकरोति, परन्तु केचन वदन्ति ईश्वरं यादकृत्य स्वीकरोति, एषा तु ईश्वरमपि न स्वीकरोति। तर्हि वेदेषु कुत्र ईश्वर तत्त्वम् अस्ति? वेदेषु केचन जनाः वदन्ति ईश्वरम् अधिकृत्य ये कुर्वन्ति ते दार्शनिकं षड्दार्शनिक आस्तिक दर्शनं। परन्तु मया किम् उक्तं यत् ईश्वरं यः स्वीकरोति सः आस्तिकः इति न कथमपि न स्वीकरणीयम् अस्ति। एषः सिद्धान्तः भ्रामकः। केवलं वेदानां प्रामाण्यं यः स्वीकरोति सः आस्तिकः। नास्तिकः वेदनिन्दकः। एतत् एव ग्राह्यम्। ईश्वरः स्वीकरोति, इदं न स्वीकार्यम्। द्वितीय अन्तिमः प्रश्नः अस्ति। यदा अहं समाजे एकस्मिन् स्थले गतवान् आसम्, किमस्ति समाजे तु गमनं भवति एव, एकः महोदयः प्रश्नं पृष्टवान् कि भवन्तः आस्तिक दर्शनं स्वीकुर्वन्ति, परन्तु नास्तिक दर्शनम् आधृत्य जीवनयापनं कुर्वन्ति, यथा भौतिक संसाधनं सर्वमेव कुर्वन्ति। भवतः दर्शने तो तेन त्यक्तेन भुञ्जीतः अस्ति, यथा चार्वाकः वदति यावत् जीवेत्, तो भवन्तः अपि तु तथा एव कुर्वन्ति। अस्य समाधानं किं देयम्? अहं तु सर्वदैव कथयामि, यद्यपि सर्वं दर्शनं सर्वाणि दर्शनानि सन्ति, परन्तु मुख्यरूपेण वयं सर्वे चार्वाकाः। संपूर्ण भौतिक वस्तूनि वयमेव सर्वे भौतिकवादिनः सन्ति। प्रयोगे वयं सर्वे चार्वाक दर्शनस्य अवलम्बिनः। अतः एव तु
तस्य अपरं नाम अस्ति लोकायत दर्शनमिति। लोकेषु लोकायत। आयतम् इदमेव दर्शनमस्ति, लोकायत। लोकायत दर्शनमस्ति। अत एव सर्वे चार्वाकिनः एव सन्ति। सिद्धांत रूपेण यत् किंचित भवेत्, परंतु व्यवहार रूपेण सर्वे चार्वाका। आस्तिक विषय यह प्रश्न, ईश्वर विषय यह प्रश्न आगच्छति। वस्तुतः वेदेषु ईश्वर तत्त्वस्य उल्लेखः नास्ति। पुराण काले त्रिदेवस्य कल्पना जाता, तदनन्तरं तत्र देवताः सन्ति। वेदेषु देवताः सन्ति, देवाः न सन्ति, देवता। देवता शब्दस्य लिंग रूपेण अस्ति। तत्र प्रकृति तत्त्वानि सन्ति, प्रकृतेः तत्त्वानि देवताः सन्ति। अतएव प्रकृति पूजकाः वयं मूलतः। आम् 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 महोदय। अस्तु, अन्यः कोऽपि? नमो नमः महोदय, अहं पप्पु अस्मि। नमः। अत्र दर्शनेषु नास्तिकानि ये दर्शनानि सन्ति ते तु पाश्चात्य एव आगतानि सन्ति, किन्तु आस्तिकानि ये सन्ति न पाश्चात्य दर्शनानि न सन्ति, नास्तिक दर्शनानि। पाश्चात्य न, पाश्चात्य अहं न कथयामि, भारतीय दर्शनानि न सन्ति। पाश्चात्य इति अस्य आशयः अस्ति यत् तत् अनन्तरम् आगतानि एतानि। न अनन्तरं नागतानि सन्ति एतानि। बुद्धः तु ख्रिस्ततः 6ठ शतक पूर्वं जातः अस्ति। अस्माकं यानि आस्तिक दर्शनस्य सूत्रग्रन्थाः सन्ति, ये ग्रन्थाः सन्ति, ते ग्रन्थाः सम्भवतः तदनन्तरं भवन्ति। अत एव इत्थं न वक्तव्यं यत् प्राचीन काले आस्तिक दर्शनम् आसीत्, तदनन्तरं नास्ति। तस्मिन् विषये सम्यक् रूपेण वक्तुं न शक्यते, परन्तु कानिचित् दर्शनानि अस्माकं बुद्धकालतः अपि पूर्वं जातानि सन्ति। भवतु प्रश्नः। आम्, तत्रैव मम प्रश्नः अस्ति यत् येषु दर्शनेषु प्रथमं दर्शनं किम् अस्ति? यथा कथ्यते यत् साङ्ख्यमेव प्रथमः। न इत्थं वक्तुं न शक्यते। सर्वप्रथमं तु दर्शनं चार्वाक दर्शनमेव अस्ति। मया पूर्वम् उक्तम् आसीत्, चार्वाक दर्शनतः पूर्वं बहूनि दर्शनानि सन्ति, येषां विवेचनं मया कृतम् आसीत्। तर्हि बहु प्राचीनकालतः अस्माकं मध्ये इतिहास लेखनं तथा नास्ति। पुनश्च अस्माकं प्राचीनाः ये ग्रन्थाः सन्ति ते लुप्ताः सन्ति। अतएव वक्तुं न शक्यते यत् किं दर्शनं प्राचीनम् अस्ति, परन्तु व्यवहार दृष्ट्या तु निश्चयेन यदा जीवनस्य आरम्भः जातः आसीत् ततः एव चार्वाक दर्शनम् अस्ति। नाम दर्शनं नासीत्, परन्तु चार्वाकस्य ये सिद्धान्ताः सन्ति तद्दृष्ट्या एव जनाः व्यवहारं कुर्वन्ति स्म इति वक्तुं शक्यते। अस्तु महोदय, तर्हि साम्प्रतिककाले एतेषां दर्शनानां कालक्रमविषये किमपि अनुसन्धानं जातम्? अस्ति। तत्र एस्.एन्. दासगुप्ता अस्ति, तस्य पञ्चखण्डेषु मम पार्श्वे अस्ति विस्तरेण। तत्र तेन विस्तरेण विवेचनं कृतमस्ति यत् केषां दर्शनानां कदा उत्पत्तिः जाता अस्ति। राधाकृष्णन् महोदयः अपि तस्य भागद्वये तस्य विवेचनम् अस्ति, तत्रापि तेन प्रतिपादितम् अस्ति, परन्तु एस्.एन्. दासगुप्तायाः विवेचनं सर्वाधिकं महत्त्वपूर्णम् अस्ति। तत्र सः प्रतिपादितवान् अस्ति। पुनश्च एषः अपि काणे महोदयः अपि धर्मशास्त्रस्य इतिहासे बहु संक्षेपेण दर्शन संप्रदायानां तेन विवेचनं कृतमस्ति। तत्र कालखण्डस्यापि उल्लेखः सोऽपि करोति। अन्येपि ग्रन्थाः भवेयुः। आं महोदय।
विवेचनम् अस्ति। सुनील कुमार कश्यप हा, नमो नमः। कथयतु। नमः। यत् यानि ग्रन्थानि लिखितवन्तः यत् यत् किमपि ग्रन्थं भवतु किन्तु समयं सम्यक्तया कुत्रापि चर्चां न कृतवन्तः दिनाङ्कम् इस्वी इत्यादि किमर्थम् इदानीं जनाः प्रश्नं कुर्वन्ति यत् ते लिखितवन्तः अनुमानेन ज्ञायते किमर्थम्। वस्तुतः अस्माकं समाजे इतिहास लेखनस्य तादृशी व्यवस्था नासीत्। यद्यपि इतिहास शब्दः बहु प्राचीनः अस्ति। वेदेष्वपि इतिहास शब्दस्य उल्लेखः प्राप्यते। इतिहास इत्थम् एव पूर्वं जातम् इति इतिहास शब्दस्य अर्थः भवति। इतिहास। परन्तु वेदेष्वपि इतिहास शब्दः आगच्छति, तथापि इतिहास लेखनस्य तादृशी व्यवस्था अस्माकं समाजे नासीत् इति। नासीत् न आसीत्। आमां तदेव ज्ञातुमिच्छामि प्रश्नः कुर्वन्ति जनाः अतः। महोदय अस्मिन् विषये इत्थमपि तु वक्तुं शक्यते कि अस्माकं ये आचार्याः आसन् ये ग्रन्थस्य रचनं कृतवन्तः ते स्वस्मिन् विषये उदारभावनया पुनश्च न वर्णनं कृतवन्तः। वयं तु पठितवन्तः स्मः, रघुवंशं पठितवन्तः, मेघदूतं पठितवन्तः, कुमारसम्भवं पठितवन्तः। कुत्रापि तत्र लिखितमस्ति किं? तस्य रचयिता कालिदासः अस्ति। अधुना किं भवति? एकमेव पद्यं लिखन्ति जनाः, तत्र स्वकीयं नाम प्रयच्छन्ति। तर्हि अस्माकं समाजे प्रदर्शनस्य स्थितिः एव नासीत्। ते कृतवन्तः, परन्तु कुत्रापि स्वकीयं नाम अपि न दत्तवन्तः सन्ति। अत एव इतिहासविषये तु कथम्? अधुना तो महोदय आधुनिक समाजे एते अहं श्रुतवान् आसं पूर्वे केचन सांसदाः पुनश्च एकः MLA इति विधायकः एते द्वन्द्वं कृतवन्तः नाम उपरि अधः कृते तथा भवति। अस्तु साहित्यं तु विशालम् अस्ति। महोदय अस्मिन् मङ्गलाचरणे वस्तुनिर्देशात्मक मङ्गलाचरणं वक्तुं शक्यते? साक्षात् विशेषस्य प्रतिपादनम् अस्ति। निर्देशात्मकं तु अस्ति एव। आम् वस्तुना साक्षात् वस्तुनः एव तु निर्देशः अस्ति। निर्देशं कुर्वन्ति। आम् परन्तु मङ्गलाचरणं नास्ति। वयं कथयामः यत् इदं मङ्गलाचरणमस्ति, परन्तु कुत्रापि इत्थं नास्ति प्रतिपादितं यत् अत्र वस्तुनिर्देशात्मकं मङ्गलाचरणम् अस्ति। महोदय इत्थं दृष्ट्या यथा दुःखत्रयस्य अभिघातदृष्ट्या तस्य विनाशं भवेत्, तो तस्य दृष्ट्या तु मङ्गलाचरणं भवितुं शक्नोति। चिन्तयतु भवान्। तस्य तु विनाशः भवति एव। ईश्वरवादी अस्ति, अत एव भवान् कथयतु। यथा कथ्यते यत् एषः यदा मैथिलीशरणगुप्तः यशोधरा इति काव्यस्य रचनां कृतवान्, तदा सः प्रारम्भे कथयति भुक्ति मुक्ति मांगू क्या तुमसे, हमें भक्ति दो अमिताभ। अमिताभ अर्थात बुद्ध। बुद्ध अस्य विरोधी आसीत्, परन्तु सः किं कथयति यत् मह्यं भक्तिं ददातु। भक्तेः विरोधं करोति बुद्ध। तथैव भवान् व्याख्यां करोतु यत् अत्र दुःखत्रयाभिघातात् इत्यत्र मङ्गलाचरण रूपेण वस्तुनिर्देशात्मकं मङ्गलाचरणम् अस्ति इति व्याख्या। उत्कले उड़ीसा प्रदेशे एकः विद्वान् एतादृशः अस्ति यः मेघदूतस्य व्याख्याम् इत्थं कृतवान् अस्ति यत् सः प्रतिपादयति यत् तत्र सर्वं मेघदूतं यदस्ति तत् भक्तिपरकम् अस्ति। विवेचनं तर्हि इत्थं विवेचनं करोतु, कोऽपि तत्र बाधां न स्थापयिष्यति। काव्यं कुर्वन्ति कवयः, रसं जानन्ति पंडिताः। ये व्याख्याकाराः भवन्ति ते महत्वपूर्णाः भवन्ति। अस्तु।
शोभनम् अद्य मम मित्राणि अपि सन्ति, तेभ्यः प्रणामाः। भवतु दर्शनशास्त्रे एते आगच्छन्ति। तर्हि आं महोदय, एकः प्रश्नः अस्ति, श्वः पृच्छामि। आधिव्याधिविषये अत्र दुःखम् आगतम् इति शब्दः चेत् श्वः पृच्छामि। भवतु आं महोदय। इदानीं शान्तिमन्त्रं भवेत् महोदय। शान्तिपाठ। आं, श्रीमन्तः रामाचलमहोदयाः कुर्वन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। प्रणमामि आचार्य, सर्वेभ्यो नमो नमः। प्रणामः। प्रणमामि महोदयः। महोदय सर्वेभ्यो नमो नमः। नमो नमः। नमो नमः महोदय। परमानंद अरे अत्र तो बिजली नास्ति। परमानंद महोदय, नमो नमः। आं, नमो नमः। किं कथयामि, भवतां पुस्तकविषये कापि सूचना अधुनापर्यन्तं नास्ति। इदानीम् इतः परं वार्तां करिष्यामि अहम्। अस्तु, भवता सह। नमो नमः। आं, नमो नमः।